अस्ति टीका तत्र प्रमेयमित्यनुवादेनैव तत्त्वसामान्यलक्षणं च उक्तम्। इदानीं श्रीनाथतीर्थटीकायामस्ति ननु तत्त्वसामान्यलक्षणम् अभिधाय एव विभागः क्रियते इति न्यूनता। न्यूनता इति दोषः। न्यूनता इति दोषस्य लक्षणं किम्? अवश्य वक्तव्यस्य अकथनं न्यूनता। न्यूनता इत्यस्य डेफिनेशन् किम्? अवश्य वक्तव्यस्य अकथनं। यद् वक्तव्यमेव अस्ति तं यदि न वदति चेत् तदा न्यूनता भवति। अत्र तत्त्वं नाम स्वतन्त्रम् अस्वतन्त्रं च द्विविधं प्रमेयं द्विविधं मतम् इति उक्तं। तत्र तत्त्वसामान्यलक्षणम् अनुक्त्वा साक्षात् विभागः तत्त्वस्य विभागः क्रियते चेत् न्यूनता भवति। किमर्थं? तत्त्वसामान्यलक्षणं नोक्तं। प्रथमं सामान्यलक्षणम् उक्त्वा तदनन्तरं तस्य विभागः कर्तव्यः। अत्र तत्त्वसामान्यलक्षणमेव नोक्तं तथा अत्र दोषः भवति खलु इति चेत् तदर्थं तत्र उक्तं तत्र प्रमेयमित्यनुवादेनैव तत्त्वसामान्यलक्षणं च उक्तम्। अत्र श्रीनाथतीर्थटीकायामस्ति वाक्यस्य अन्वयः कथमस्ति? प्रमेयं स्वतन्त्रं परतन्त्रं चेति द्विविधमिति हि वाक्यवृत्तिः। कथं किं? प्रमेयं श्लोकस्य अन्वयः कथं? प्रमेयं स्वतन्त्रं परतन्त्रं चेति द्विविधम् इति तत्र वाक्यस्य अन्वयः। तत्र किं प्रथमं किम् उक्तं? प्रमेयम् इति उक्तं। तत्र प्रमेयमित्यनुवादेनैव किं ज्ञायते? तत्त्वसामान्यलक्षणं किम् इति ज्ञायते। तथा च तत्र प्रमेयमित्यनुवादांशः प्रमेयमिति अनुवादांशः तथा च लक्षणं किं भवति? तथा अनुवादकरणेन लक्षणं किं भवति? प्रमितिविषयत्वं तत्त्वम्। तत्त्वम् इत्यस्य सामान्यलक्षणं किं? तत्त्वम् अंदरेनो प्रमितिविषयत्वं। प्रमायाः अथवा प्रमिति नाम ज्ञानं। प्रमाज्ञानं। प्रमिति नाम यथार्थज्ञानं। यथार्थज्ञानस्य यः विषयः भवति तत् तत्त्वं। प्रमिति नाम यथार्थज्ञानं। प्रमिति तिन् प्रत्यय यथार्थज्ञानं। यथार्थज्ञानस्य यद्विषयः भवति तत् तत्त्वं भवति इति प्रमितिविषयत्वं तत्त्वम् इति सामान्यलक्षणम् उक्तम्। तत्र सामान्यलक्षणम् उक्तम् इति कृत्वा तदनन्तरं विभागः क्रियते इति कारणेन तत्र कोऽपि दोषः नास्ति। इदं समीचीनं नास्ति। तत्त्वलक्षणं यदुक्तं तत् समीचीनं न अनारोपितं तत्त्वम् इति तत्त्वसामान्यलक्षणं भवेत् खलु इति जिज्ञासा अस्ति। तद् अहं श्वः अवगतं खलु? आम् आचार्य। आचार्य अत्र अनुवादेन इति उक्तमस्ति तत् अनुवाद नाम अत्र किम् आचार्य? प्रमेयमिति अनुवादेनैव तत्त्वसामान्यलक्षणम्। अनुवाद नाम किम् आचार्य? अनुवाद नाम किं? तत् मूलग्रन्थे उल्लिखितस्य पुनः कथनं। मूले स्वतन्त्रं परतन्त्रं च प्रमेयम् इति मूले उक्तं तत् कुत्र अनुदितः आचार्य इत्युक्ते? अत्र प्रकरणे अनुदितः। अनुवाद नाम मूले यदस्ति तस्य पुनः कथनम् अन्यत्र पुनः कथनम् इत्येव किल आचार्य? आमाम् आम्। तर्हि अत्र मूले प्रमेयम् इति अस्ति, अनुवाद अन्यत्र कुत्र इति वक्तव्ये किं वक्तव्यम् आचार्य? अस्मिन् प्रकरणे तत्त्वविवेके प्रकरणे प्रकरणे नाम ग्रन्थे वा किं? मया तत्त्वविवेके एव प्रमेयं स्वतन्त्रं परतन्त्रं च प्रमेयं द्विविधं मतम् इति अस्ति। प्रकरणे बादरायणकृतग्रन्थे अस्ति खलु। ओहो तस्य अत्र अनुवादः क्रियते खलु। अस्मिन् प्रकरणे अनुवादः क्रियते। सः विषयः एव अत्र अस्मिन् प्रकरणे अनुवादः क्रियते। तत् कः भवति? प्रमेयमिति अनुवादः भवति। मूलम् इत्युक्ते बादरायणग्रन्थे इति वक्तव्यम्। अनुवाद नाम अत्र तत्त्वविवेकग्रन्थे। तस्यापि तत्त्वविवेक इत्येव नाम। इदं श्लोकः कोटेशन् आचार्य अथवा श्रीमदाचार्य स्वयं रचितम्? आम् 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 कोटेशन् सर्वमपि कोटेशन् एव। आचार्य साक्षित्वेन संवादित्वेन तयोः मध्ये अन्तरमस्ति वा? न साक्षित्वेन इस् इक्वल् टु संवादित्वेन। साक्षित्वेन इति पदस्य संवादित्वेन इत्यर्थः। आचार्य अत्र ग्रन्थकर्ता इति श्रीमदानन्दतीर्थ भगवत्पादाचार्य विरचितः तत्त्वविवेकः इति उच्यते। विरचित नाम अत्र कथं स्वीकर्तव्य आचार्य इदं कोटेशन् इति चेत्? तदेव यथा
कृष्णामृतमहार्णवः आचार्यैः कृता इति उच्यते खलु। हा अतः पुराणैः तत्र तत्र उक्तः तत्र तत्र निरूपिताः श्लोकाः सङ्गृहीताः। एडिटिङ्ग् इत्युक्ते कम्पैल् कृतमिति। समीचीनं। तर्हि इदं तावत् भगवता व्यासेन तत्र तत्र उक्तम्, इदं सर्वं सङ्गृहीतम् इति न भगवता व्यासेन तत्त्ववेक इति कश्चन ग्रन्थः कृतः, तत्तु बृहत् ग्रन्थः अस्ति इति सामान्येन उद्देशः प्रमेयम् इति पदेन संख्यान उक्तविषयेषु संवादप्रमाणत्वेन प्रतिपादिताः श्लोकाः तेषां सङ्ग्रहः अत्र कृतः। तर्हि इदं क्रमः यदस्ति तत्त्ववेक ग्रन्थे, तत् क्रमः एवं क्रमेण 1 2 3 इति तत्र न भवति, इत्युक्ते न भवेत् वा। एवम् अस्तु, तर्हि श्वः अनुवादस्य प्रारम्भं कुर्वन्तु। तत्र यद्मया तत्र यत्र यत्र व्याख्यानविशेषः उक्तः तत्र तत्र टिक् कुर्वन्तु, अनन्तरम् अन्यथा विस्मरणं भवति। अस्तु तर्हि नमस्कारः आचार्य। हरे पाठं कुर्मः। हरे नमस्ते।